येषां जीवनमास संस्कृतमयं जीवातु भूताश्च ये। येषां जीवनमास संस्कृतमयं जीवातु भूताश्च ये संजाताः किल संस्कृतस्य नितरां तेजस्विनः पंडिताः। ये सारस्वत साधनां प्रगुणितां कृत्वा पुनर्लेभिरे दिव्यं ज्ञानमयं वपुः रुचिकरं तेभ्यो महद्भ्यो नमः। सर्वेभ्यो नमो नमः। समस्तेऽपि देशे अस्मिन् मासे संस्कृतमहोत्सवः सोत्साहं समायोज्यते। आयोजनेऽस्मिन् विश्वविद्यालयेषु विशिष्य कश्चन संरम्भो भवति। सप्ताहावधि तत्र सर्वमेव संस्कृतमयं भाति। वस्तुतस्तु संस्कृतदिवसायोजनस्य इयमेव सार्थकता यत् न केवलं सप्ताहावधि अपितु अनिशं संस्कृतमयमेव जीवनं भवेत्। निरन्तरं संस्कृतं हृदये तिष्ठेत। संस्कृतमयं चिन्तनं संस्कृतमयं च जीवनं भवेत्। प्रतिश्वासं प्रतिस्पन्दं संस्कृतं येन जीव्यते तत्कृते जायते नित्यं संस्कृतस्य महोत्सवः। प्रतिश्वासं प्रतिस्पन्दं संस्कृतं चेन्न जीव्यते तस्य नाम्ना ससंरम्भम् उत्सवायोजनेन किम्। अतएव येषां जीवने संस्कृतं तथा विश्रान्तं यत् संस्कृतमयमेव तेषां कायः प्रतिभाति तैः अस्माभिः एतत् शिक्षणीयम्। ये ज्ञानविग्रहाः संस्कृतविग्रहाः मनीषिणः अभूवन्। क्वचित् पुरातने काले याज्ञवल्क्य कपिलकणाद गौतमसदृशाः अथवा ततः परं प्रशस्तपादवात्स्यायन नागार्जुन दिङ्नाग शंकराचार्याभिनव गुप्त सदृशाः अथवा अर्वाचीने काले गंगाधर शास्त्री शिवकुमार शास्त्री श्रीपाद दामोदर सातवलेकर इत्याद्याः एतेषां जीवने यथा संस्कृतं समुल्ललास तथा अस्माकं जीवने संस्कृत समुल्लासः भवेत्। संस्कृतमयम् अस्माकं जीवनं स्यात्। तत् कथं स्यात् इति संस्कृतमहोत्सवस्य आयोजनव्याजेन अस्माभिश्चिन्तनीयम्। तत्कृते च तथा यतनीयम्। एते महापुरुषाः केनापि विशिष्टेन प्रयोजनेन संस्कृतभाषायाः अर्जनं कृतवन्तः। संस्कृतभाषा तेषां हृदि तथा तिष्ठति। तस्य कृते किमपि विशिष्टं प्रयोजनं तैः साध्यते। तत् प्रयोजनं वर्तते ज्ञानात्मकस्य कायस्य प्राप्तिः, महतः आनन्दस्य प्राप्तिर्वा। यो वै भूमा तत्सुखम् इति यस्य कृते उपनिषत्सु प्रोक्तं तस्य भूम्नः अधिगमः चेतनायाः कञ्चुकानां बन्धनानां च समाप्तिः। संस्कृतभाषायाः अर्जनेन अध्ययनेन अनुशीलनेन एतत् सर्वं सिद्ध्येत। वृत्तयेऽपि संस्कृतं कामं पठ्यतां तेन वृत्तिः प्राप्यतां। परस्परं व्यवहारायापि संस्कृतं प्रयुज्येत। किन्तु स्वकीयस्य चैतन्यस्य विकासाय ऊर्ध्वारोहणाय स्वकीय मुक्तये संस्कृतं वस्तुतः अध्येतव्यम्। एकं मुख्यं प्रयोजनं संस्कृताध्ययनस्य भवति। अन्यानि च कानिचित् गौणानि प्रयोजनानि स्युः। मुख्यं प्रयोजनं तु चैतन्यस्य समुल्लासः, मुक्तेः अधिगमः। सर्वेषां मुक्तिः यथा भवति सर्वेषां चैतन्यं कञ्चुकैः बन्धनैः मुक्तं यथा भवति तत्तु मुख्यं प्रयोजनं। गौणं प्रयोजनं वृत्तिसम्पादनं, व्यवहारनिर्वाहः, सम्प्रेषणं विचाराणां परस्परं जनेषु। एतानि गुणानि प्रयोजनानि भवन्ति
एतेषां प्रयोजनानां सिद्धिस्तु सौकर्येण अन्येषां विषयाणाम् अध्ययनेन अन्यासां भाषाणां ज्ञानेन अपि भवितुमर्हति। केचन भाषाः अस्माभिः स्वतः एव जन्मना आरभ्य परिवारे कुटुम्बे श्रूयन्ते, ते सहजं ज्ञायन्ते। ताभिर्भाषाभिरपि गुणानि एतानि प्रयोजनानि सिद्ध्यन्ति, किन्तु संस्कृतेन यत् प्रयोजनं सिद्ध्यति मुख्यं तत् ताभिः भाषाभिः न तथा साधयितुं शक्येत। अतएव मुख्यं प्रयोजनम् अवश्यं तत्र तिष्ठतु, सिद्ध्येत। संस्कृतं महते प्रयोजनाय भूम्ना अधिगमाय अध्येतव्यम्, अल्पाय प्रयोजनाय केवलं नाध्येतव्यम्। महत् यत् प्रयोजनं वर्तते तत्तु चेतनायाः ऊर्ध्वारोहणं संस्कारवत्या गिरा तत् सम्पादयितुं शक्येत। संस्कृतं वस्तुतः यत्र समग्रा संस्कृतिः विश्रान्ता संस्काराः यस्य अनुशीलनेन उन्मीलन्ति, तेन सुसंस्कृतं व्यक्तित्वं जायते, परिष्कृतं व्यक्तित्वं जायते। चेतनायाः कञ्चुकानि बन्धनानि तेन अपगतानि भवन्ति। एतत् सर्वं कथं साध्येत इति अस्माभिः अवधेयं। संस्कृतम् अस्माकं हृदये तिष्ठेत्, अस्माकं हृदयं संस्कृतं भवेत्, हृदयाच्च संस्कृतं निर्गतं भवेत् इति यदि एतादृशी दृष्टिर्वर्तते, एतादृशी यदि साधना वर्तते, तर्हि महत् प्रयोजनं संस्कृतानुशीलनेन साधयितुं शक्यते। या भाषा आवैदिककालात् आकालिदासात् आमाघात् परिष्कारं गमिता, सा अस्माकं चेतनायाः परिमार्जनमपि कुर्यात्। बलात् कृत्रिमतया संस्कृतनाम्ना आविष्क्रियमाणा भाषा तु न तथा कर्तुं प्रभवेत्। व्यावहारिकं संस्कृतम् अभ्यासाय यदि उपादीयते तत् भवतु नाम, तस्य उपादेयता वर्तते। तदर्थं ये प्रयत्नाः विधीयन्ते ते अवश्यं क्रियन्ताम्, तान् अहं प्रशंसामि। किन्तु यदि तैः संस्कृतस्य संस्काराः नैव जागृति, संस्काराः संस्कृतस्य नैव उन्मिषन्ति, भाषायाः सहजः प्रवाहः यदि अपचीयते, तैः अवरुध्यते वा, भाषायाः नैसर्गिकं रूपं निराकृत्य अन्यासां भाषाणाम् अन्धानुकरणधिया यदि कापि वचनावली चीयते, तर्हि संस्कृतस्य गौरवं संस्कृतत्वमेव नश्यति, संस्कृतस्य सौष्ठवं ह्रसति, संस्कृतस्य संस्कृतिस्तत्र नैव उल्लसेत् इति अस्माभिः अवधेयम्। व्यवहारिकता सम्पादन संरम्भे कथं संस्कृतस्य संस्कृतत्वमेव विनाशितं भवति क्वचित् क्वचित् इति तथ्यं साधयितुमहं बहूनि उदाहरणानि दातुं शक्नोमि, किन्तु अत्र सौकर्याय अवबोधाय एकम् उदाहरणं प्रस्तौमि। संस्कृतस्य अन्तर्जाले बहवः कार्यक्रमाः सन्ति शिक्षणाय। कश्चन कोशः प्राप्यते, अनेके कोशाः सन्ति। एकः कोशः वर्तते डिक्शनरी ऑफ स्पोकन संस्कृत इति नाम्ना। महता प्रयत्नेन साधितः असौ कोशः। अत्यन्तम् उपादेयः कोशः वर्तते इत्यपि न संशीति लेशः। मयापि यथावसरं तस्य उपयोगः क्रियते, किन्तु तत्र परम्परां विहाय सरलीकरणाय संस्कृतस्य स्वकीयतैव क्वचित् क्वचित् तथा कथित व्यावहारिकता संपादनाय नाशिता। एकं वाक्यं तत्र दत्तं कस्यचित् प्रयोगस्य सिद्धये, प्रयोगसिद्धये वा, अथवा व्यवहारे संस्कृतवाक्यानि कथं प्रयुज्येरन् इति ज्ञापनाय एतादृशानि वाक्यानि तत्र दत्तानि। एकं वाक्यं तादृशं तत्र वर्तते। प्रथमदिनात् आरभ्य अनिलः तस्य जीवशास्त्रवर्गं न इष्टवान् इति वाक्यं वर्तते। इदं कीदृशं संस्कृतम्? एतादृशं संस्कृतं यत् साहित्यम् अस्माभिः अधीयते तत्र न क्वचित् दृष्टम्। इदं तु निर्मितं संस्कृतं वर्तते, इदं कृत्रिमं संस्कृतं वर्तते। भाषायाः नद्याः इव यः प्रवाहः वर्तते
तत् आगतम इदम न वर्तते। तो भाषाया सहज प्रवाहेण यद अनागतम वर्तते तेन भाषा नश्यति, तस्य तादृश प्रयोगेन भाषा नश्यति। यतोहि भाषा स्यन्दमाना काचन नदी इव वर्तते, कृत्रिमैः प्रयासैः तस्य प्रवाहस्य अवरोधो विधीयते यदि, तर्हि तत्र तस्या भाषायाः वैलक्षण्यं नश्येत। इदं वस्तुतः अन्यस्यां भाषायां यत् चिन्तितं तदेव संस्कृते उदीरितं। तच्चिन्तनम् आत्मसान् न कृतं, तच्चिन्तनं हृदयगतं न जातं, हृदयंगमं न जातम्। अन्यस्यां भाषायां वाक्यं तस्य अनुवादः, संस्कृतानुवादः कृतः, अनुवादः क्रियतां, किन्तु तत्र संस्कृतस्य वैलक्षण्यं, संस्कृतस्य अभिज्ञानं, संस्कृतत्वं, संस्कृतपरिचयस्तत्र स्यात्। अनिल disliked his biology class from day one इति वाक्यं संस्कृते कथं प्रयुज्येत इति बोधाय एतादृशं वाक्यं तत्र निर्मितं। प्रथमदिनादारभ्य अनिलः तस्य जीवशास्त्रवर्गं न इष्टवान्। एतत् किमर्थम् एतादृशं वाक्यं वक्तव्यं? यत् सहजं संस्कृतं मम हृदयात् निस्सरति तत् प्रथमदिनात् अनिलाय तस्य जीवशास्त्रवर्गो न अरोचत इति सहजं निस्सरति। यदि ज्ञायते यत् इयं परंपरा संस्कृतस्य वर्तते, इयम् पाणिनेः प्रचलिता परंपरा वर्तते, रुच्यर्थानां प्रीयमाणा, तत्र रुच धातु योगे चतुर्थी विभक्ति स्यात्, सहजा प्रयोगाः एतादृशाः क्रियन्ते, परंपरायां सर्वत्र प्रसिद्धाः सन्ति, ते सहजतया अवगम्यन्ते। यद्यत् साहित्यम् अस्माभिः पठ्यते तत्र हृदय विश्रान्ताः सन्ति एतादृशाः प्रयोगाः, तर्हि एतादृशस्य कृत्रिमवाक्यस्य निर्मिते आवश्यकता न भवति। तदर्थं किमर्थम् एतादृशः कोलाहलः, महान् प्रयासो वा क्रियेत? तत्र अस्माकं भाषायाः दर्शनं नश्यति। अस्माकं भाषायाः दर्शनं किं वर्तते? यदेकः शब्दः सम्यक् ज्ञातः साधु प्रयुक्तः स्वर्गे मर्त्ये च कामधुक् भवति। तो शब्दानां यत् सौष्ठवं, शब्दानां यत् मर्म वर्तते तत् परिज्ञाय यदि वाक्यानि निस्सरन्ति हृदयात्, तर्हि तत् स्वर्गः सृष्टः स्यात्, आनन्दः सृष्टः स्यात्। अन्यथा तु तत्र अपचयः, अपक्षयः स्यात्, भाषायाः क्षयः स्यात्, अस्माकं संस्कृतेः क्षयः स्यात्। यतोहि तत्र संस्कृतिर्विश्रान्ता वर्तते। पाणिनिना यः नियमः वर्तते केवलं सूत्रमेव तत्र नास्ति, तत्र किञ्चित् दर्शनं वर्तते, प्रतिसूत्रं किञ्चित् दर्शनम् अनुस्यूतं वर्तते। किमर्थं रुच्यर्थानां प्रीयमाण इति नियमः कृतः? तत्र किमर्थं चतुर्थी विभक्ति उपादेया स्यात्? तत्र किमपि तत्र दर्शनं प्रतिफलति। अतएव तद्दर्शनं स्वतः एव हृदयंगमं जायते। पाणिनिर्यदि नाधीतः, केवलं संस्कृत साहित्यस्य परंपरा, अस्माकं महाकवीनां या परंपरा वर्तते सैव ज्ञाता स्यात्, सहजं ज्ञाता भवति सा तु। यतोहि काव्यानि अत्यन्तं रमणीयानि सन्ति, ते हृदयप्रसादं कुर्वन्ति, आनन्दं ते जनयन्ति, तैः स्वतः एव परंपरा अस्माकं हृदये विश्राम्यति, साक्षात्कृता भवति। अतएव प्रथमदिनादारभ्य अनिलः तस्य जीवशास्त्रवर्गं न इष्टवान्, एतादृशस्य वाक्यस्य प्रयोगस्य आवश्यकता न भवति, सहजमेव तस्मै जीवशास्त्रवर्गो न अरोचत इति मुखात् सहजं निस्सरेत्। अतएव कृत्रिमता यदि आपाद्यते, निर्माय तर्हि तत्र भाषायाः हननं भवति। कृत्रिमा भाषा यदा यदा निर्मिता, ते कदापि चिरजीविन्यो नैव जाताः। कैश्चित् एस्पेरान्तो भाषा निर्मिता, किन्तु स्वल्पेनैव कालेन सा क्षयं गता। यदि कृत्रिमं संस्कृतं निर्मीयते तर्हि भाषायाः क्षयः स्यात्। अविनाशी संस्कृतं यद्वर्तते तत्तु परशतं समाभ्य अस्माभिः अधिगतं वर्तते। तदस्माकं धमनीषु प्रवहति, अस्माकं रक्ते तत् प्रवहति। सहजं
निस्सरति तेन महान् आनन्दः जायते, किन्तु तत्रापि आनन्दः केचित् प्राप्येत। प्रथमदिनात् अनिलः स्ववर्गं न इष्टवान् इति कथनेनापि अहं संस्कृतं वदामि इति ध्यायम् इति चिन्तयतः तस्य आनन्दावाप्तिः स्यात्, किन्तु आनन्दाभासः स्यात्, वास्तविकः आनन्दः सः न स्यात्। कामदुःख तत्र शब्दो न भवति। एवमेव यादृशं संस्कृतं तत्र प्रयुक्तं तत्तु वास्तविकं संस्कृतं न भवति, संस्कृताभासस्तत्र भवति। तो अस्माकं प्रयोजनं संस्कृताभासेनैव सिद्ध्यतु इति यदि कथ्यते, वयं तु संस्कृतं सरलीकृत्य व्यावहारिकतां सम्पादयामः। येन आसेतो हिमाचलात् एकैव भाषा संस्कृतं प्रयुज्येत, सम्पर्कभाषां तां करिष्यामः, सर्वं संस्कृतं भवेत् केवलं, सर्वे जनाः संस्कृतम् अभ्यस्यन्तु वदन्तु इति यदुच्यते तत्र वयं वदामः यदियं यथार्था परिस्थितिः अस्य देशस्य नास्ति। यतोहि आसनातनकालात् बहुभाषिकता अस्य देशस्य अभिज्ञानं वर्तते, अस्य देशस्य लक्षणमेव वर्तते यद् बह्व्यः भाषाः आसनातनकालात् अत्र आसन्, एका भाषा केवलम् आसीत् इति तु न। जनं बिभ्रति बहुधा विवाचसं नानाधर्माणं पृथिवी यथौकसम् इति वैदिकः ऋषिः अथर्ववेदे कथयति यत् अस्यां धरित्र्यां नाना भाषाः मानवाः वदन्ति, विवाचसाः सन्ति मनुष्याः, और नाना धर्मान् नाना मतानि ते पालयन्ति इति तत्र बहुभाषिकता वर्तते, तत्र बहुत्वं वर्तते, बहुत्वं तत्र सहजं समुद्गच्छति। भाषाविषये एकस्याः भाषायाः उत्पत्तयः अन्याः भाषायाः सन्ति इति तथा वक्तुं न शक्यते। यानि वैखरीरूपाणि सन्ति भाषाणां तेषु एतत् न भवति। संश्लेषणात्मिका या भाषा वर्तते तस्याः भाषायाः प्रसूतयः विश्लेषणात्मिका भाषा न भवितुमर्हन्ति। अहं करोमि इति वाक्यात् मैं करता हूँ इति वाक्यं न निर्गच्छेत्, यतोहि तत्र हूँ इति आगतः। रामः एतत् कार्यं कृतवान्, राम ने यह कार्य किया इति तत्र ने आगतं, तत्तु तस्याः भाषायाः वैलक्षण्यं वर्तते, तत्तु संस्कृतान्न आगतं स्यात्, तस्य संरचनैव भिन्ना वर्तते, सा संरचना संस्कृतान्नागता स्यात्, अतएव सा भाषा तिष्ठति इति वैदिकः ऋषिः कथयति। यद् अन्याः भाषाः सन्ति तेषु शब्दावली क्वचित् समाना वर्तते, बहुशः समाना स्यात्, वाक्यानि क्वचित् समानानि सन्ति, आवाहनकाः समानानि सन्ति, यतोहि परस्परं पोषयन्ति इमा भाषा। संस्कृतम् एताः भाषा पोषयति, अन्याश्च इमा भाषा संस्कृतं पोषयन्ति, तेन परस्परम् उपकार्योपकारकभावः, परस्परं पोष्यपोषकभावः एतासु भाषासु विलसति वर्तते वा। अतएव सर्वा भाषाः अस्माभिः रक्षणीयाः। एका भाषा तिष्ठेत् इति यद् दर्शनं वर्तते तत्तु अस्माकं दर्शनं न वर्तते, तद् बलाद् आरोपितं दर्शनं वर्तते। केन आरोपितं? ये पाश्चात्याः सन्ति, ये औपनिवेशिकशासकाः अस्माकम् आसन्, तैः आरोपितम् एतद् दर्शनं वर्तते। तेषाम् एतद् दर्शनं वर्तते यदेका भाषा आदौ आसीत्। अस्माकं वैदिकः ऋषिः कथयति यत् बह्व्यः भाषाः आदौ एव आसन्, किन्तु तेषां बाइबल ग्रन्थे लिखितं यत् एका भाषा आसीत्, आदमेन किञ्चित् आदमस्य चित्ते काचन पापभावना आगता, अतएव असौ स्वर्गात् बहिष्कृतः, तेन सृष्टिः तत्र उत्पन्ना, मानवाः प्रादुर्भूताः, ते मानवाः बाबिल् टावेर् इति नाम्ना स्तम्भं तत्र निर्मापयन्ति स्म स्वर्गप्राप्तये। स्वर्गं यावत् ते स्तम्भोच्छायं कुर्वन्ति स्म। ईश्वरः तत्र चिन्तयामास यदि इमे मानवाः एतादृशं महद् स्तम्भं निर्मान्ति
क्वचित् स्वर्गं ते पुनः प्राप्नुयुः अतएव तान् असौ भ्रंशयामास तेषां भाषा भव्या भवन्तु इति शापं दत्तवान्। अतएव बहुभाषिकता तेषां कृते पाश्चात्यानां कृते कश्चन शापः वर्तते, अस्माकं कृते वरदानं वर्तते। यतोहि नाना भाषा सन्ति ता परस्परं पोषयन्ति, तेन संस्कृतयः विलसन्ति, नाना संस्कृतयः देशे विलसन्ति, नाना परम्परा संस्कृते विलसन्ति। एका परम्परा एका संस्कृतिर्नास्ति। इयं या तत्र इदं यद् बहुत्वं वर्तते तदस्माकं देशस्य अभिज्ञानं वर्तते। अतएव मूलं वर्तते संस्कृतं, तदेव रक्षामः, अन्याः भाषा नश्यन्ति यदि तर्हि नश्यन्तु इति यदि कथ्यते तदपि सर्वथा परम्परायाः क्षतिकारकं वर्तते, अनुचितं वा स्यात्। यथा एकस्याः नद्याः अपरा नदी नैव प्रादुर्भवितुं शक्नुयात्। गंगा गंगोत्रीतः प्रादुर्भवति, यमुना यमुनोत्रीतः प्रादुर्भवति, गंगाता यमुना नैव प्रादुर्भवति। भाषा नदी इव भवति, नदी इव सहजं प्रवहति। सा स्वकीयेन प्रवाहेण अन्यां भाषां पोषयेत्, तस्याः प्रवाहं वर्धयेत् वा, अथवा तस्याः प्रवाहेण अनुग्रहीता वा स्यात् इति तु संभाव्यते। किन्तु तत्र एका भाषा जननी न स्यात्। यथा एकस्मात् वृक्षात् अन्यः वृक्षः न अंकुरितः स्यात्, आम्रवृक्षात् पारिजातपादपः नैव अंकुरितः स्यात्। तो भाषा वृक्षः भवति, तस्य शाखा प्रशाखा भवन्ति। भाषा नदी भवति, तस्य प्रवाहाः भवन्ति, तस्य नाना धारा भवन्ति। ता धारा अन्याभिः भाषा नदीनां धाराभिः संगमं निर्मान्ति। तेन क्वचित् भाषा महासंगमो जायेत, किन्तु तत्र जन्यजनक भावो न भवति, पोष्यपोषक भावः, अनुग्राह्यानुग्राहक भावः भवति। इत्येव अस्माकं भाषागताया परिस्थितिर्वर्तते, तस्याः मर्म वर्तते। भाषावैज्ञानिकैरपि इदमेव इदानीं वस्तुतः साध्यते, प्रतिपाद्यते। ये वस्तुतः भाषावैज्ञानिकाः सन्ति, तत्र पूर्णचन्द्र शर्मा गुलेरी महान् संस्कृतपण्डितः, तेन एतत् साधितम्। अन्येपि ये भाषावैज्ञानिकाः सन्ति ते एतदेव अभिप्रयन्ति। अस्य देशस्य समेषां भाषाणाम् एका भाषा मूलं वर्तते इति विचारः पाश्चात्येभ्यः समागतः वर्तते। अयम् आधिपत्यवादिनी या संस्कृतिर्वर्तते, साम्राज्यवादिनी या संस्कृतिर्वर्तते, एकाधिपत्यवादिनी या संस्कृतिर्वर्तते, तस्याः उद्गतः अयं विचारः वर्तते। अतएव भाषासु परस्पर पोष्य पोषक भाव पुरस्सरं संस्कृतम् अन्याः भाषाः पोषयतु, अन्याश्च भाषाः संस्कृतं समृद्धिं नयन्तु। यतोहि अन्याभ्यः भाषाभ्यः संस्कृतेन न किमपि ग्रहीतम् इत्यपि मिथ्यैव धारणा वर्तते। कुमारिलभट्टः कथयति यत् संस्कृते तमिळ् भाषायाः एते शब्दाः सन्ति। उदाहरणीकृत्य वदति यत् इमे शब्दाः संस्कृते तमिळ् भाषातः आगतः। महान् आचार्य, महान् मीमांसकः, प्राकृत भाषायाः अपि संस्कृते शब्दाः आगताः सन्ति। आभाणकाः अन्यासां भाषाणां संस्कृते बहवः आगच्छन्ति, सहजम् उपादीयन्ते। भाषायाः सहज प्रवाहे अन्याभिः भाषाभिः, भाषा नदीभिः संस्कृतभाषायाः महानदी या वर्तते सा संगमं विदधाति, स्वयमपि ता भाषा अनुगृह्णाति, ताभिश्च अनुग्रहीता भवति। अतएव संस्कृत महोत्सवस्य इदमेव मर्म वर्तते यत् संस्कृतं पोष्यतां, संस्कृतम् अस्माकं हृदये संविशेत, हृदयगता भाषा भवेत्, हृदयंगमं भवेत्। तत् कथं स्यात्? या परंपरा वर्तते, या
महाकवीनां परंपरा वर्तते, या अनुचानानां परंपरा वर्तते, सा इदं प्रथमतया रक्षणीया। आ परस्सहस्रं समाभ्य सा परंपरा महानदीव प्रवहमाणा वर्तते। ताम् अपाकृत्य कृत्रिमं यदि किंचित् निर्मीयते तर्हि रुद्धजलाशयवत् तत् शुष्कं स्यात्। एतदेव कथयित्वा अत्र विरमामि। सर्वेभ्यो भूयो भूयो धन्यवादाः।